राजोवाच निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंसृतिः प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने योऽसावलीनप्रकृतेर्गुणसर्गः पुनः पुनः अधर्मलक्षणानानरकाश्चोपवर्णिताः मन्वन्तरश्च व्याख्यात आद्यस्वायम्भुवो यतः प्रियव्रतोत्तानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्राद्रिनदीनदवनानि च धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजद्विभुः अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयातनान्येयात्तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच न चेदिहैवापचितिं यथा हंसः कृतस्य कुर्यान्मनोक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः तस्मात् पुरैवाश्विह पापनिष्कृतौ यतेतमृत्योरविपद्यदात्मनः दोषस्य दृष्ट्वा गुरुलाघवं यथाभिषक्चिकित्सेत रुजान्निदानवित्। राजोवाच दृष्टश्रुताभ्यां यत्पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चित्तमथो कथम् क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमथो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्मनिर्हारो न ह्यात्यन्तिक इष्यते अविद्वदधिकारित्वात् प्रायश्चित्तं विमर्शनम् नाश्नतः पथ्यमेवान्नं व्याधयोऽभिभवन्ति हि एवं नियमकृद्राजञ्छनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यान्नियमेन यमेन च देहवाग्बुद्धिजन्धीरा धर्मज्ञाः श्रद्धयान्विताः क्षिपन्त्यघं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघन्धुन्वन्ति कार्त्स्न्येन नीहारमिव भास्करः न तथा ह्यघवान् राजन् पूयेत तपादिभिः यथा कृष्णार्पितप्राणस्तत्पूरुषनिषेवया सध्रीचीनो ह्ययं लोके पन्थाः क्षेमो कुतो भयः सुशीलाः साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि जीर्णानि नारायणपराङ्मुखैः न वै पुनन्ति राजेन्द्रसुरा कुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागियैरिह न ते यमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः अत्रैवोदाहरन्तीममितिहासं पुरातनम् दूतानां विष्णुयमयोः संवादन्तन्निबोध मे कान्यकुब्जे द्विजः कश्चिद्दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्याः संसर्गदूषितः बन्द्यक्षैः कैतवैश्चौर्यैर्गर्हितां वृत्तिमाश्रितः बिभ्रत्कुटुम्बमशुचिर्यातयामास देहिनम् एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् अष्टाशीत्यायुषः समाः तस्य प्रवयसः पुत्रा दश तेषां तु यो वमः बालो नारायणो नाम्ना पित्रोश्च दयितो भृशम् सबद्धहृदयस्तस्मिन्नर्भके कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशम् भुञ्जानः प्रपिबङ्खादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकम् स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिञ्चकारतनये बाले नारायणाह्वये
सपाशहस्तां स्त्रीन् दृष्ट्वा पुरुषान् भृशदारुणान् वक्रतुण्डानूर्ध्वरोम्ण आत्मानन्नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयम् प्लावितेन स्वरेणोच्चैराजुहावाकुलेन्द्रियः निशम्यं म्रियमाणस्य मुखतो हरिकीर्तनम् भर्तुर्नाम महाराजपार्षदाः सहसा पतन् विकर्षतोऽन्तर्हृदयात् दासीपतिमजामिलम् यमप्रेष्यान् विष्णुदूता वारयामासुरोजसा ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयं प्रतिषेद्धारो धर्मराजस्य शासनम् कस्य वा कुत आयाताः कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः सर्वे पद्मपलाशाक्षाः पीतकौशेयवाससः किरीटिनः कुण्डलिनोलसत्पुष्करमालिनः सर्वे च नूत्नवयसः सर्वे चारुचतुर्भुजाः धनुर्निषङ्गासि गदाशङ्खचक्राम्बुजश्रियः दिशो वितिमिरालोकाः कुर्वन्तः स्वेन रोचिषा किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ श्रीशुक उवाच इत्युक्ते यमदूतैस्ते वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदं मेघनिर्ह्रादया गिरा विष्णुदूता ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्चाधर्मस्य लक्षणम् कथं स्विध्रियते दण्डः किं वास्यस्थानमीप्सितम् दण्ड्याः किङ्कारिणः सर्वे आहोस्वित्कतिचिन्नृणाम् यमदूता ऊचुः वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुम येन स्वधान्यमी भावा रजः सत्त्वतमोमयाः गुणनामक्रियारूपैर्विभाव्यन्ते यथा तथम् सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनीदिशः कालस्वयं धर्म इति ह्येते धर्मस्य साक्षिणः एतैरधर्मो विज्ञातस्थानं दण्डस्य युज्यते सर्वे क्रमानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति ह्यभद्राणि विपरीतानि चानघाः कारणं गुणसङ्गोऽस्ति देहवान्न ह्यकर्मकृत् येन यावान् यथा धर्मो ह्यधर्मो वा समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै यथेह देवप्रवरास्त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्रानुमीयते वर्तमानोऽन्ययोः कालो गुणाभिज्ञापको यथा एवं जन्मानयोरेतद्धर्माधर्मनिदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यथाज्ञस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेदपूर्वमपरन्नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतच्छोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेऽनुसंसृतिं पुंसि हर्षशोकभयार्तिदम् देह्यज्ञोजितषड्वर्गो निच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः लब्ध्वा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः
आसीत् स एव न चिराद् ईशसङ्गाद्विलीयते अयं च श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवाकं मन्त्रविच्छुचिः गुरुवज्ञतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतिः सर्वभूतसृहृत्साधुर्मितवागनसूयकः एकदासौ वनं यातः पितृसन्देशकृद्विजः आदाय तत आवृत्तः फलपुष्पसमित्कुशान् ददर्शकामिनं कञ्चिच्छूद्रं सह भुजिष्यया पीत्वा तु मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथन्नीव्याह्युपेतन्निरपत्रपम् क्रीडन्तमनुगायन्तं हसन्तमनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामहृच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत् सत्त्वं यथाश्रुतं न शशाक समाधातुं मनोमदनवेपितम् तन्निमित्तस्मरव्याजग्रहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद्विररामः तामेव तोषयामास पितृयेणार्थेन यावता ग्राम्यैर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वभार्यामप्रौढाङ्कुले महति लम्भिताम् विससर्जाचिरात् पापस्वैरिण्यापाङ्गविद्धधीः इतस्ततश्चोपनिन्येन्यायतोऽन्यायतो धनम् बभारास्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसौ शास्त्रमुल्लङ्घ्य स्वैराचार्यार्यगर्हितः अवर्तत चिरं कालमघायुरशुचिर्मलात् ततयेनं दण्डपाणेः सकाशं कृतकिल्बिषम् नेष्यामो कृतनिर्वेशं यत्र दण्डेन शुध्यति बादरायणिरुवाच एतत्ते भगवद्दूता यमदूताभिभाषितम् उपधार्याथ तान् राजन् प्रत्याहुर्नयकोविदाः विष्णुदूता ऊचुः अहो कष्टं धर्मदृशामधर्मः स्पृशते सताम् यत्रादण्ड्येष्वपापेषु दण्डो यैर्ध्रियते वृथा प्रजानां पितरो ये च शास्तारः साधवः समाः यदि स्यात्तेषु वैषम्यङ्कं यान्ति शरणं प्रजाः यद्यदाचरति श्रेयानितरस्तत्तदीहते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते यस्याङ्के शिर आधाय लोकस्वपिति निर्वृतः स्वयं धर्ममधर्मं वा न हि वेद यथा पशुः स कथं ह्यर्पितात्मानं कृतमैत्रमचेतनं विस्रम्भणीयो भूतानां सघृणो द्रोग्धुमर्हति अयं हि कृतनिर्वेशो जन्मकोट्यहंसामपि यद्व्याजहार विवशो नाम स्वस्त्ययनं हरेः एतेनैव ह्यघोनोऽस्य कृतं स्यादघनिष्कृतं यदा नारायण इति जगाद चतुरक्षरम् स्तेन सुरापो मित्रधृग्ब्रह्मः गुरुतल्पगः स्त्रीराजपितृगोहन्ता ये च पातकिनोपरे सर्वेषामप्यघवतामिदमेव सुनिष्कृतम् नाम व्याहरणं विष्णोर्यतस्तद्विषया मतिः न निष्कृतैरुदितैर्ब्रह्मवादिभिस्तथा विशुध्यत्यघवान् व्रतादिभिः यथा हरेर्नामपदैरुदाहृतैस्तदुत्तमश्लोकगुणोपलम्भकम् नैकान्तिकं तद्धिकृतेऽपि निष्कृते मनः पुनर्धावति चेदसत्पथे तत्कर्मनिर्हारमभीप्सतां हरेर्गुणानुवादः खलु सत्त्वभावनः अथैनं मापनयत कृताशेषाघनिष्कृतम् यदसौ भगवन्नामं म्रियमाणः समग्रहीत् साङ्केत्यं पारिहास्यं वा स्तोभं हेलनमेव वा वैकुण्ठनामग्रहणम् अशेषाघहरं विदुः
पतितस्खलितो भग्नः सन्दष्टस्तप्त आहतः हरिरित्यवशेनाह पुमान्नार्हति यातनाम् गुरूणां च लघूनां च गुरूणि च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्वोक्तानि महर्षिभिः तैस्तान्यघानि पूयन्ते तपोदानव्रतादिभिः नाधर्मबीजं हृदयं तदपीशाङ्घ्रिसेवया धर्मो योऽयमुपन्यस्तः परमस्तु सनातनः क्रियते हरः शुद्धिरात्मनो वाससो यथा नैकान्तशुद्धिः स्यात् कर्तुः क्रियया कर्तृता यतः अकर्तुरात्मनस्तस्माद् भजेतानीह या हरिम् अज्ञानादथवाज्ञानादुत्तमश्लोकनाम यत् सङ्कीर्तितमघं पुंसो दहत्येधो यथा नलः यथा गदं वीर्ययुतं सूपयुक्तं यदृच्छया अजानतोऽप्यात्मगुणं कुर्यान्मन्त्रोऽप्युदाहृतः पतिं वः पृच्छत भटा धर्मेऽस्मिन् यदि संशयः स वेद परमं गुह्यं धर्मस्य भगवान् यमः। श्रीशुक उवाच एवं ते सुविनिर्णीय धर्मं भागवतं नृप तं याम्यपाशान्निर्मुच्य विप्रं मृत्योरमुमुचन् इति प्रत्युदिता याम्या दूता याता यमान्तिकम् यमराज्ञे यथा सर्वमाचचक्षुररिन्दमा द्विजः पाशाद्विनिर्मुक्तो गतभिः प्रकृतिं गतः ववन्दे शिरसा विष्णोः किङ्करान् दर्शनोत्सवः तं विवक्षुमभिप्रेत्य महापुरुषकिङ्कराः सहसा पश्यतस्तस्य तन्त्रान्तर्दधिरे नघ अथाजामिल आकर्ण्यदूतानां यमकृष्णयोः धर्मं भागवतं शुद्धं त्रैविद्यं च गुणाश्रयम् भक्तिमान् भगवत्याशु माहात्म्यश्रवणाद्धरेः अनुतापो महानासीत् स्मरतो शुभमात्मनः अहो मे परमं कष्टमभूदविजितात्मनः येन विप्लावितं ब्रह्मवृषल्याञ्जायतात्मना धिङ्मां विगर्हितं सद्भिर्दुष्कृतं कुलकज्जलम् हित्वा बालां सतीं योऽहं सुरापामसतीमगाम् वृद्धावनाथौ पितरौ नान्यबन्धू तपस्विनौ अहो मयाधुना त्यक्तावकृतज्ञेन नीचवत् सोऽहं व्यक्तं पतिष्यामि नरके भृशदारुणे धर्मघ्नाः कामिनो यत्र विन्दन्ति यमयातनाः किमिदं स्वप्नमाहोस्वित् साक्षाद्दृष्टमिहाद्भुतम् क्व याता अद्य ते ये मां व्यकर्षन् पाशपाणयः अथ ते क्व गताः सिद्धाश्चत्वारश्चारुदर्शनाः व्यमोचयन्नीयमानं बद्ध्वा पाशैरधो भुवः अथापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यथा म्रियमाणस्य नाशुचेर्वृषलीपतेः वैकुण्ठनामग्रहणं जिह्वा वक्तुमिहार्हति क्व चाहङ्कितवः पापो ब्रह्मोज्झो निरपत्रपः क्व च नारायणेत्येतद्भगवन्नाम मङ्गलम् सोऽहं तथा यतिष्यामि यतचित्तेन्द्रियानिलः यथा न भूय आत्मानमन्धे तमसि मज्जये विमुच्यतमिमं बन्धमविद्याकामकर्मजम् सर्वभूतसुहृद्दान्तो मैत्रः करुण आत्मवान् मोचये ग्रस्तमात्मानं योषिन्मय्यात्ममायया विक्रीडितो यथैवाहं क्रीडामृग इवाधमः ममाहमिति देहादौ हित्वा मिथ्यार्थधीर्मतिं धास्ये मनो भगवति शुद्धं तत्कीर्तनादिभिः इति जातसुनिर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारमुपेयाय मुक्तसर्वानुबन्धनः
स तस्मिन् देवसदन आसीनो योगमास्थितः प्रत्याहृतेन्द्रियग्रामो युयोजमन आत्मनि ततो गुणेभ्य आत्मानं वियुज्यात्मसमाधिना युजे भगवद्धाम्नि ब्रह्मण्यनुभवात्मनि यर्ह्युपारतधीस्तस्मिन्नद्राक्षीत् पुरुषान् पुरः उपलभ्योपलब्धान् प्राग्ववन्दे शिरसा द्विजः हित्वा कलेवरं तीर्थे गङ्गायां दर्शनादनु सद्यस्वरूपं जगृहे भगवत्पार्श्ववर्तिनाम् साकं विहाय सा विप्रो महापुरुषकिङ्करैः हैमं विमानमारुह्य ययौ यत्र श्रियः पतिः एवं स विप्लावितसर्वधर्मो दास्याः पतिः पतितो गर्ह्यकर्मा निपात्यमानो निरये हतव्रतः सद्यो विमुक्तो भगवन्नाम गृह्णन् नातः परं कर्म निबन्धकृन्तनं मुमुक्षतां तीर्थपदानुकीर्तनात् न यत्पुनः कर्मसु सज्जते मनोरजस्तमोभ्यां कलिलन्न चान्यथा य एवं परमं गुह्यमितिहासमघापहम् शृणुयाच्छ्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं गच्छेन्नेक्षितो यमकिङ्करैः यद्यप्यमङ्गलो मर्त्यो विष्णुलोके महीयते म्रियमाणो हरेर्नाम गृणन् पुत्रोपचारितम् अजामिलोऽप्यगान्मुक्तिं किमुतः श्रद्धया गृणन् राजोवाच निशम्य देवः स्वभटोपवर्णितं प्रत्याह किन्तानपि धर्मराजः एवं हताज्ञो विहितान् मुरारेर्नैदेशिकैर्यस्य वशे जनोऽयम् यमस्य देवस्य न दण्डभङ्गः कुतश्च नर्षे श्रुतपूर्व आसीत् एवं मुने वृश्चति लोकसंशयन्न हि त्वदन्य इति मे विनिश्चितम् बादरायणिरुवाच भगवत्पुरुषैराजन्याम्याः प्रतिहतोद्यमाः पतिं विज्ञापयामासु ह्यमं संयमनीपतिम् यमदूता ऊचुः कति सन्तीह शास्तारो जीवलोकस्य वै प्रभो त्रैविध्यं कुर्वतः कर्मफलाभिव्यक्तिहेतवः यदि स्युर्बहवो लोके शास्तारो दण्डधारिणः कस्य स्यातान्न वा कस्य मृत्युश्चामृतमेव च किन्तु शास्त्रबहुत्वे स्याद्बहूनामिह कर्मिणाम् शास्त्रत्वमुपचारो हि यथा मण्डलवर्तिनाम् अतस्त्वमेको भूतानां सेश्वराणामधीश्वरः शास्ता दण्डधरो नॄणां शुभाशुभविवेचनः तस्य ते विहतो दण्डो नृलोके वर्ततेऽधुना चतुर्भिरद्भुतैः सिद्धैराज्ञाते विप्रलम्भिता नीयमानन्तवादेशादस्माभिर्यातनागृहम् व्यमोचयन् पातकिनं छित्त्वा पाशान् प्रसह्यते तांस्ते वेदितुमिच्छामो यदि नो मन्यसे क्षमम् नारायणेत्यभिहिते मा भैरित्याययुर्द्रुतम् श्रीशुक उवाच इति देवः स आपृष्टः प्रजासंयमनो यमः प्रीतस्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेः यम उवाच परो मदन्यो जगतस्तस्थुषश्च ओतं प्रोतं पटवद्यत्र विश्वम् यदंशतोऽस्य स्थितिजन्मनाशानस्योतवद्यस्य वशे च लोकः यो नामभिर्वाचि जनन्निजायां बध्नाति तन्त्यामिव दामभिर्गाः यस्मै बलिन्त इमे नाम कर्मभिर्निबन्धबद्धाश्चकिता वहन्ति अहं महेन्द्रो निरतिः प्रचेताः सोमोऽग्निरीशः पवनोऽर्को विरिञ्चः आदित्यविश्वे वसवोऽथ साध्या मरुद्गणा रुद्रगणाः ससिद्धाः अन्ये च ये विश्वसृजो मरेषा भृग्वादयो स्पृष्टरजस्तमस्काः यस्ये हि तन्न विदुस्पृष्टमायाः सत्त्वप्रधाना अपि किं ततोऽन्ये
यं वै न गोभिर्मनसा सुभिर्वा हृदा गिरा वासुभृतो विचक्षते आत्मानमन्तर्हृदि सन्तमात्मनाञ्चक्षुर्यथैवाकृतयस्ततः परम् तस्यात्मतन्त्रस्य हरेरधीशितुः परस्य मायाधिपतेर्महात्मनः प्रायेण दूता इह वै मनोहराश्चरन्ति तद्रूपगुणस्वभावाः भूतानि विष्णोः सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भुतानि रक्षन्ति तद्भक्तिमतः परेभ्यो मत्तश्च मर्त्यानथ सर्वतश्च धर्मं तु साक्षाद्भगवत्प्रणीतन्न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतो नु विद्याद्धरचारणादयः स्वयंभूर्नारदः शम्भुः कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्वैयासकिर्वयम् द्वादशैते विजानीमो धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यज्ञात्वा मृतमश्नुते एतावानेव लोकेऽस्मिन् पुंसां धर्मः परस्मृतः भक्तियोगो भगवति तन्नामग्रहणादिभिः नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकाः अजामिलोऽपि येनैव मृत्युपाशादमुच्यत एतावतालमघनिर्हरणाय पुंसां संकीर्तनं भगवतो गुणकर्मनाम्नाम् विकृष्य पुत्रमघवान् यदजामिलोऽपि नारायणेति म्रियमाण इयाय मुक्तिम् प्रायेण वेद तदिदन्न महाजनो यन्देव्या विमोहितमतिर्बतमाययालम् त्रय्याञ्जडीकृतमतिर्मधुपुष्पितायां वैतानिके महति कर्मणि युज्यमानः एवं विमृश्य सुधियो भगवत्यनन्ते सर्वात्मना विदधते खलु भावयोगम् ते मे न दण्डमर्हन्त्यथ यद्यमीषां स्यात्पातकं तदपि हन्त्युरुगायवादः ते देवसिद्धपरिगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदत हरेर्गदयाभिगुप्तान्नैषां भयन्न च वयं प्रभवाम दण्डे तानानयध्वमसतो विमुखान् मुकुन्दपादारविन्दमकरन्दरसादजस्रम् निष्किञ्चनैः परमहंसकुलैरसज्ञैः जुष्टाद्गृहे निरयवर्त्मनि बद्धतृष्णान् जिह्वा न वक्ति भगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमति यच्छिर एकदापि तानानयध्वमसतो कृतविष्णुकृत्यान् कृष्णाङ्घ्रिपद्ममधुलिट्न पुनर्विसृष्टमाया गुणेषु रमते वृजिनावहेषु अन्यस्तु कामहत आत्मरजः प्रमार्ष्टुमीहेत कर्म यत एव रजः पुनः स्यात् तत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायणः स्वपुरुषैर्यदसत्कृतन्नः स्वानामहो न विदुषां रचिताञ्जलीनां क्षान्तिर्वरीयसि नमः पुरुषाय भूम्ने श्रीशुक उवाच इत्थं स्वभर्तृगदितं भगवन्महित्वं संस्मृत्य विस्मितधियो यमकिङ्करास्ते तेनाच्युताश्रयजनं प्रतिशङ्कमाना द्रष्टुं च बिभ्यति ततः प्रभृति स्म राजन् तस्मात् संकीर्तनं विष्णोर्जगन्मङ्गलमंहसाम् महतामपि कौरव्यविध्येकान्तविनिष्कृतम् शृण्वतो गृणतो वीर्याण्युद्दामानि हरेर्मुहुः यथा सुजातया भक्त्या शुद्धेन्नात्मा व्रतादिभिः इतिहासमिमं गुह्यं भगवान् कुम्भसम्भवः कथयामास मलय आसीनो हरिमर्चयन् राजोवाच देवासुरनृणां सर्गो नागानां मृगपक्षिणां सामासिकस्त्वया प्रोक्तो यस्तु स्वायम्भुवेन्तरे तस्यैव व्यासमिच्छामि श्रोतुं ते भगवन् यथा अनुसर्गं यथा शक्त्या ससर्ज भगवान् परः सूत उवाच इति सम्प्रश्नमाकर्ण्य राजर्षेर्बादरायणिः
प्रतिनन्द्य महायोगी जगादमुनिसत्तमाः। ऋषिरुवाच यदा प्रचेतसः पुत्रा दश प्राचीनबर्हिषः अन्तः समुद्रादुन्मग्ना ददृशुर्गान् द्रुमैर्वृताम्। द्रुमेभ्यः क्रुध्यमानास्ते तपोदीपितमन्यवः मुखतो वायुमग्निं च ससृजुस्तद्दिधक्षया। ताभ्यां निर्दह्यमानांस्तानुपलभ्य कुरुद्वः राजोवाच महान् सोमो मन्युं प्रशमयन्निव। माद्रुमेभ्यो महाभागा दीनेभ्यो द्रोग्धुमर्हथ विवर्धयिषवो यूयं प्रजानां पतयः स्मृताः। आदौ प्रजापतिपतिर्भगवान् हरिरव्ययः वनस्पतीनोषधीश्च ससर्जोर्जमिषं विभुः। अन्नञ्चराणामचराह्यपादः पादचारिणाम् अहस्ताहस्तयुक्तानां द्विपदां चतुष्पदः। यूयञ्च पित्रान्वादिष्टा देवदेवेन चानघाः प्रजासर्गाय हि कथं वृक्षान् निर्दग्धुमर्हथ। आतिष्ठत सतां मार्गं कोपं यच्छत दीपितम् पित्रा पितामहेनापि दुष्टं वः प्रपितामहैः। तोकानां पितरौ बन्धुदृशः पक्ष्मस्त्रियः पतिः नृपः प्रजानां भिक्षूणां गृह्यज्ञानां बुधः सुहृत्। अन्तर्देहेषु भूतानाम् आत्मास्ते हरिरीश्वरः सर्वं तद्धिष्ण्यमीक्षध्वमेवं वस्तोषितो ह्यसौ। यः समुत्पतितं देह आकाशान्मन्युमुल्बणम् आत्मजिज्ञासया यच्छेत् स गुणानतिवर्तते। अलन्दग्धैर्द्रुमैर्दीनैः शेषाणां शिवमस्तु वः वार्क्षी ह्येषा वरा कन्या पत्नीत्वे प्रतिगृह्यताम्। इत्यामन्त्र्यवरारोहां कन्यामाप्सरसीं नृप सोमो राजा ययौ दत्त्वा ते धर्मेणोपयेमिरे। तेभ्यस्तस्यामभूद्राजन् दक्षः प्राचेतसः किल यस्य प्रजाविसर्गेण लोका आपूरितास्त्रयः। यथा ससर्ज भूतानि दक्षो दुहितृवत्सलः रेतसा मनसा चैव तन्ममावहितः शृणु। मनसैवासृजत्पूर्वं प्रजापतिरिमाः प्रजाः देवासुरमनुष्यादीन्नभस्थलजलौकसः। तमबृंहितमालोक्य प्रजासर्गं प्रजापतिः विन्ध्यपादानुपव्रज्य सोचरद्दुश्चरन् तपः। तत्राघमर्षणं नाम तीर्थं पापहरं परम् उपस्पृश्यानुसवनं तपसा तोषयद्धरिम्। अस्तौषीद्हंसगुह्येन भगवन्तमधोक्षजम् तुभ्यं तदभिधास्यामि कस्यातुष्यद्यतो हरिः। प्रजापतिरुवाच नमः परायावि तथानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टधाम्ने गुणतत्त्वबुद्धिभिर्निवृत्तमानावधये स्वयंभुवे। न यस्य सख्यं पुरुषो वेत्ति सख्युः सखावसन् संवसतः पुरेऽस्मिन्। गुणो यथा गुणिनो व्यक्तदृष्टिस्तस्मै महेशाय नमस्करोमि। देहोऽसवोक्षामनवो भूतमात्रानात्मानमन्यं च विदुः परं यत् सर्वं पुमान् वेद गुणाश्च तज्ञो न वेद सर्वज्ञमनन्तमीडे। यदोपरामो मनसो नामरूपरूपस्य दृष्टिस्मृतिसम्प्रमोषात् य ईयते केवलया स्वसंस्थया हंसाय तस्मै शुचिसद्मने नमः। मनीषिणोऽन्तर्हृदि सन्निवेशितं स्वशक्तिभिर्नवभिश्च त्रिवृद्भिः वह्निं यथा दारुणि पाञ्चदश्यं मनीषया निष्कृशन्तीह गूढम्। स वै ममाशेषविशेषमाया निषेधनिर्वाणसुखानुभूतिः स सर्वनामा स च विश्वरूपः प्रसीदतामनिरुक्तात्मशक्तिः। यद्यन्निरुक्तं वचसा निरूपितं धियाक्षभिर्वा मनसा वोतयस्य मा भूत्स्वरूपं गुणरूपबृंहितं स वै गुणापाय निसर्गलक्षणः।
यस्मिन् यतो येन च यस्य यस्मै यं यो यथा कुरुते कार्यते वा परावरेषां परमं प्राक् स्वसिद्धं तद्ब्रह्म तद्धेतुरनन्यदेकम् यच्छक्तयो वदतां वादिनां वै विवादसंवादभुवो भवन्ति कुर्वन्ति तेषां मुहुरात्ममोहं तस्मै नमोऽनन्तगुणाय भूम्ने अस्तीति नास्तीति च वस्तुनिष्ठयोरेकस्थयोर्भिन्नविरुद्धधर्मयोः अपेक्षितं किञ्चन साङ्ख्ययोगयोः समं परं ह्यनुकूलं बृहत्तत् योऽनुग्रहार्थं भजतां पादमूलम् अनामरूपो भगवाननन्तः नामानि रूपाणि च जन्मकर्मभिर्भेजे समह्यं परमः प्रसीदताम् यः प्राकृतैर्ज्ञानपथैर्जनानां यथाशयन् देहगतो विभाति यथानिलः पार्थिवमाश्रितो गुणं स ईश्वरो मे कुरुतान्मनोरथम् श्रीशुक उवाच इति स्तवैः संस्तुवतः स तस्मिन्नघमर्षणे प्रादुरासीत् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुपर्णांसे प्रलम्बाष्टमहाभुजः शङ्खचक्रासि चर्मेषु धनुः पाशगदाधरः पीतवासा घनश्यामः प्रसन्नवदने क्षणः वनमालानिवीताङ्गो लसच्छ्रीवत्सकौस्तुभः महाकिरीटकटकस्फुरन्मकरकुण्डलः काञ्च्यङ्गुलीयवलयनूपुराङ्गदभूषितः त्रैलोक्यमोहनं रूपं बिभ्रत्रिभुवनेश्वरः वृतो नारदनन्दाद्यैः पार्षदैः सुरयूथपैः स्तूयमानोऽनुगायद्भिः सिद्धगन्धर्वचारणैः रूपं तन्महदाश्चर्यं विलक्ष्यागतसाध्वसः ननामदण्डवद्भूमौ प्रहृष्टात्मा प्रजापतिः न किञ्चनोदीरयितुमशकत्तीव्रया मुदा आपूरितमनोद्वारो ह्रदिन्य इव निर्झरैः तन्तथा वनतं भक्तं प्रजाकामं प्रजापतिं चित्तज्ञः सर्वभूतानामिदमाह जनार्दनः श्रीभगवानुवाच प्राचेतसमहाभागसंसिद्धस्तपसा भवान् यच्छ्रद्धया मत्परया मयि भावं परं गतः प्रीतो हन्ते प्रजानाथ यत्ते स्याद्ब्रह्मणं तपः ममैष कामो भूतानां यद्भूयासुर्विभूतयः ब्रह्मा भवो भवन्तश्च मनवो विबुधेश्वराः विभूतयो मम ह्येता भूतानां भूतिहेतवः तपो मे हृदयं साक्षात् तनुर्विद्याक्रियाकृतिः अङ्गानि क्रतवो जाता धर्म आत्मा सवस्सुराः अहमेवेदमासाग्रे नान्यत् किञ्चान्तरं बहिः सञ्ज्ञानमात्रमव्यक्तं प्रसुप्तमिव विश्वतः मय्यनन्तगुणेऽनन्ते गुणतोऽनन्तविग्रहे यदासीत्तत एवाद्य स्वयंभूः समभूदजः स वै यदा महादेवो मम वीर्योपबृंहितः मेने कल्पमिवात्मानमुद्यतः सर्गकर्मणि अथ मे भिहितो देवस्तपोतप्यतदारुणम् नवविश्वसृजो युष्मान् येनादावसृजद्विभुः एषा पञ्चजनस्याङ्गदुहिता वै प्रजापतेः असिक्नी नाम पत्नीत्वे प्रजेश प्रतिगृह्यताम् मिथुनव्यवायधर्मस्त्वं प्रजासर्गमिमं पुनः मिथुनव्यवायधर्मिण्यां भूरिशो भावयिष्यसि त्वत्तोऽधस्तात् प्रजाः सर्वा मिथुनीभूय मायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिम् इत्युक्त्वा मिषतस्तस्य भगवान् विश्वभावनः स्वप्नोपलब्धार्थ इव तत्रैवान्तर्दधे हरिः बादरायणिरुवाच तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञान् अयुतं पुत्रा न जनयद्विभुः
अपृथग्धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजासर्गे प्रतीचीं प्रययुर्दिशम् तत्र नारायणसरस्तीर्थं सिन्धुसमुद्रयोः सङ्गमो यत्र सुमहन्मुनिसिद्धनिषेवितम् तदुपस्पर्शनादेव विनिर्धूतमलाशयाः धर्मे पारमहंस्ये च प्रोत्पन्नमतयोऽप्युत ते पुस्ते तप एवोग्रं पित्रादेशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः उवाच चाथ हर्यश्वाः कथं स्रक्ष्यथ वै प्रजाः अदृष्ट्वान्तं भुवो यूयं बालिशा बत बालकाः तथैकपुरुषं राज्यं बिलञ्चादृष्टनिर्गमम् बहुरूपां स्त्रियञ्चापि पुमांसं पुंश्चलीपतिम् नदीमुभयतो वाहां पञ्चपञ्चाद्भुतं गृहम् क्वचिद्धं सञ्चित्रकथं क्षुरान्तं च स्वयं भ्रमिम् कथं स्वपितुरादेशमविद्वांसो विपश्चितः अनुरूपमविज्ञाय अहो सर्गं करिष्यथ श्रीशुक उवाच तन्निशम्याथ हर्यश्वा औत्पत्तिकमनीषया वाचः कूटं च देवर्षे स्वयं विममृषुर्धिया भूः क्षेत्रं बीजसंज्ञस्य यदनादिनिबन्धनम् अदृष्ट्वा तस्य निर्वाणं किमसत्कर्मभिर्भवेत् एक एवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तमदृष्ट्वा भवं पुंसः किमसत्कर्मभिर्भवेत् पुमान्नापैति यद्गत्वा बिलं स्वर्गगतो यथा प्रत्यगात्मा विद इह किमसत्कर्मभिर्भवेत् नानारूपात्मनो बुद्धिस्वैरिणीव गुणान्विता तन्निष्ठामगतस्येह किमसत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्गतिरबुधस्येह किमसत्कर्मभिर्भवेत् सृष्ट्यप्ययकरीं मायां वेलाकूलान्तवेगिनीं मत्तस्य तदविज्ञानात् किमसत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषोद्भुतदर्शनः अध्यात्ममबुधस्येह किमसत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनम् विविक्तपदमज्ञात्वा किमसत्कर्मभिर्भवेत् कालचक्रं भ्रमिन्तीक्ष्णं सर्वं निष्कर्षयेज्जगत् स्वतन्त्रमबुधस्येह किमसत्कर्मभिर्भवेत् शास्त्रस्य पितुरादेशं यो न वेदनिवर्तकम् कथं तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकमेधसः प्रययुस्तं परिक्रम्य पन्थानमनिवर्तकम् स्वरब्रह्मणि निर्भाते हृषीकेशपदाम्बुजे खण्डं चित्तमावेश्य लोकानन्वचरन्मुहुः नाशन्निशम्य पुत्राणां नारदाच्छीलशालिनाम् अन्वतप्यतकः शोचन् सुप्रजास्त्वं शुचां पदम् स भूयः पाञ्चजन्यायामजेन परिसान्त्वितः पुत्रा न जनयद्दक्षः शबलाश्वान् सहस्रिणः तेऽपि पित्रा समादिष्टाः प्रजासर्गे धृतव्रताः नारायणसरो जग्मुर्यत्र सिद्धास्तु पूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्मपरमन्ते पुस्तत्र महत्तपः अभक्षाः कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन्मन्त्रमिममभ्यसन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्रप्रजासर्गधियो मुनिः उपेत्य नारदः प्राहवचः कूटानि पूर्ववत् दाक्षायणाः संशृणुत गदतो निगमं मम
अन्विच्छतानुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्राता योऽनुतिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषो मरुद्भिः सह मोदते। एतावदुक्त्वा प्रययौ नारदो मोघदर्शनः तेऽपि चान्वगमन्मार्गं भ्रातॄणामेव मारिष। सध्रीचीनं प्रतीचीनं परस्यानुपथं गताः नाद्यापि ते निवर्तन्ते पश्चिमायामिनीरिव। एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतं पुत्रनाशमुपाशृणोत्। चुक्रोधनारदायासौ पुत्रशोकविमूर्च्छितः देवर्षिमुपलक्ष्याहरुषा प्रस्फुरिताधरः। दक्ष उवाच अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाध्वकार्यर्भकाणां भिक्षोर्मार्गः प्रदर्शितः। ऋणैस्त्रिभिरमुक्तानाम् अमीमांसितकर्मणाम् विघातश्रेयसः पापलोकयोरुभयोः कृतः। एवं त्वन्निरनुक्रोशो बालानां मतिभिद्धरेः पार्षदमध्ये चरसि यशोहानिरपत्रपः। ननु भागवता नित्यं भूतानुग्रहकातराः ऋते त्वां सौहृदघ्नं वैरङ्करमवैरिणाम्। नेत्थं पुंसो विरागस्यात्त्वया केवलिना विना मन्यसे यद्युपशमं स्नेहपाशनिवर्तनम्। नानुभूय न जानाति पुमान् विषयतीक्ष्णताम् निर्विद्यते स्वयं तस्मान्न तथा भिन्नधीः परैः। यन्नस्त्वं कर्मबन्धानां साधूनां गृहमेधिनाम् कृतवानसि दुर्मर्षं विप्रियन्तवमर्षितम्। तन्तुकृत्तनयानान् त्वमभद्रमचरः पुनः तस्माल्लोकेषु ते मूढ न भवेद्भ्रमतः पदम्। श्रीशुक उवाच प्रतिजग्राह तद्बाढन्नारदः साधुसम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वरः स्वयम्। श्रीशुक उवाच ततः प्राचेतसोऽसिज्ञामनुनीतः स्वयंभुवा षष्टिं सञ्जनयामास दुहितॄः पितृवत्सलाः। ददौ स दशधर्माय कश्यपाय त्रयोदश कालस्य नयने युक्ताः सप्तविंशतिमिन्दवे। भूताङ्गिरः कृशाश्वेभ्यो द्वे द्वे तार्क्ष्यस्य चापराः नामधेयान्यमूषान् त्वं सापत्यानां च मे शृणु। यासां प्रसूतिप्रभवैर्लोका आपूरितास्त्रयः भानुर्लम्बा ककुब्जामिर्विश्वा साध्या मरुत्वती वसुर्मुहूर्ता संकल्पा धर्मपत्न्यः सुतान् शृणु। भानोस्तु वेदऋषभ इन्द्रसेनस्ततो नृप विद्योत आसील्लम्बायास्ततश्च स्तनयित्नवः। ककुभः सङ्कटश्चासीत् कीकटस्तनयो यतः भुवो दुर्गाणि जामेयाः स्वर्गो नन्दिस्ततोऽभवत्। विश्वे देवास्तु विश्वायाम् अप्रजांस्तान् प्रचक्षते साध्यो गणस्तु साध्यायाम् अर्थसिद्धिस्तु तत्सुतः। मरुत्वांश्च जयन्तश्च मरुत्वत्यां बभूवतुः जयन्तो वासुदेवांश उपेन्द्र इति यं विदुः। मौहूर्तिका देवगणा मुहूर्तायाश्च जग्निरे यथा फलं प्रयच्छन्ति भूतानां स्वस्वकालजम्। सङ्कल्पायाश्च सङ्कल्पः कामः सङ्कल्पजः स्मृतः वसवोष्टौ वसोः पुत्रास्तेषान्नामानि मे शृणु। द्रोणः प्राणो ध्रुवोऽर्कोऽग्निर्दोषो वस्तुर्विभावसुः द्रोणस्याभिमतेः पत्न्या हर्षशोकभयादयः। प्राणस्योर्जस्वती भार्या सह आयुः परोजवः ध्रुवस्य भार्या धरणी त्वसूतविविधाः पुरः।
अर्कस्य वासना भार्या पुत्रास्तर्षादयः स्मृताः अग्नेर्भार्या वसोर्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः दोषस्य शर्वरी पुत्रः शिंशुमारो हरेः कला वस्तोराङ्गिरसी पुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषो भूद्विश्वेशाद्या मनोः सुताः विभावसोरसूतोषा व्युष्टं रोचिषमातपम् पञ्चयामोऽथ भूतानि येन जाग्रति कर्मसु भूतस्य भार्या भूताया रुद्रा एकादश स्मृताः सुरूपासूतभूतस्य भार्या रुद्रांश्च कोटिशः रैवतोजो भवो भीमो वाम उग्रो वृषा कपिः अजैकपादहिर्बुद्ध्यो बहुरूपो महानिति रुद्रांश्च पार्षदांश्चान्यान् घोरान् प्रेतविनायकान् प्रजापतेरङ्गिरसस्वधा पत्नी पितॄनथ अथर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सती कृशाश्वोर्चिषि भार्यायान् धूमकेतुमजीजनत् धिषणायां वेदशिरा देवलञ्च सुतं मनुम् तार्क्ष्यस्य विनता कद्रुः पतङ्गी यामिनी इति पतङ्ग्यसूतपतगान् यामिनी शलभानथ विनतासूतगरुडं साक्षाद्यज्ञेशवाहनम् सूर्यसूतमनूरुञ्च कद्रूर्नागाननेकषः कृत्तिकादीनि नक्षत्राणीन्दोः पत्न्यस्तु भारत दक्षशापात्सोनपत्यस्तासु यक्ष्मग्रहार्दितः पुनः प्रसाद्यतं सोमः कलालेभे क्षयेधिताः शृणु नामानि लोकानां मातॄणां शङ्कराणि च कश्यपपत्नीनां यत्प्रसूतमिदं जगत् अदितिर्दितिर्दनुः काष्ठा अरिष्टा सुरसा इला मुनिः क्रोधवशा ताम्रासुरभिः सरमातिमिः तिमेर्यादोगणा आसन् श्वापदाः सरमासुताः सुरभेर्महिषा गावो ये चान्ये द्विषफा नृप ताम्रायाश्येन गृध्राद्या मुनेरप्सरसाङ्गणाः दन्दशूकादयः सर्पा राजन् क्रोधवशात्मजाः इलाया भूरुहाः सर्वे यातु धानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठाया द्विषफेतराः सुतादनोरेकषष्टिस्तेषां प्राधानिकं शृणु द्विमूर्धा शम्बरोरिष्टो हयग्रीवो विभावसुः अयो मुखः शङ्कुशिराः स्वर्भानुः कपिलोरुणः पुलोमा वृषपर्वा च एकचक्रोऽनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तिस्तु दुर्जयः स्वर्भानोः सुप्रभां कन्यामुवाहनमुचिः किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुता याश्च चतस्रश्चारुदर्शनाः उपदानवी हयशिराः पुलोमा कालिका तथा उपदानवीं हिरण्याक्षः क्रतुर्हयशिरान् नृप पुलोमां कालिकाञ्च द्वे वैश्वानरसुते नृप उपयेमे च भगवान् कश्यपो ब्रह्मचोदितः पौलोमाः कालिकेयाश्च दानवा युद्धशालिनः तयोः 60 यज्ञघ्नांस्ते पितुः पिता जघानस्वर्गतो राजन्येक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां 100 चैकमजीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं य उपागतः अथातः श्रूयतां वंशो योदितेरनुपूर्वशः यत्र नारायणो देवस्वांशेनावातरद्विभुः विवस्वानर्यमापूषा त्वष्टाथ सविता भगः धाता विधाता वरुणो मित्रः शक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासूयत वै मनुम् मिथुनं च महाभागयमन् देवं यमीन् तथा
सैव भूत्वाथ वडवानासत्यौ सुषुवे भुवि छायाशनैश्चरं लेभे सावर्णिं च मनुन्ततः कन्याञ्च तपतीं या वै वव्रे संवरणं पतिम् अर्यण्णो मातृका पत्नी तयोश्चर्षणयः सुताः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषा नपत्यः पिष्टादो भग्नदन्तो भवत्पुरा योऽसौ दक्षाय कुपितं जहास विवृतद्विजः त्वष्टुर्दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तया जज्ञे विश्वरूपश्च वीर्यवान् तं वव्रिरे सुरगणा स्वश्रीयन् द्विषतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् राजोवाच यस्य हेतोः परित्यक्ता आचार्येणात्मनः सुराः एतदा चक्ष्व भगवन् शिष्याणामक्रमं गुरौ श्रीशुक उवाच इन्द्रस्त्रिभुवनैश्वर्यमदोल्लङ्घितसत्पथः मरुद्भिर्वसुभिरुद्रैरादित्यैरुभुभिर्नृप विश्वे देवैश्च साध्यैश्च नासत्याभ्यां परिश्रितः सिद्धचारणगन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधराप्सरोभिश्च किन्नरैः पतगोरगैः निषेव्यमाणो भगवान् स्तूयमानश्च भारत उपगीयमानो ललितमास्थानाध्यासनाश्रितः पाण्डुरेणातपत्रेण चन्द्रमण्डलचारुणा युक्तश्चान्यैः पारमेष्ठ्यैश्चामरव्यजनादिभिः विराजमानः पौलोम्या सहार्धासनया भृशम् स यदा परमाचार्यं देवानामात्मनश्चः नाभ्यनन्दत सम्प्राप्तं प्रत्युत्थानासनादिभिः वाचस्पतिं मुनिवरं सुरासुरनमस्कृतं नोच्चचालासनादिन्द्रः पश्यन्नपि समागतम् ततो निर्गत्य सहसा कविराङ्गिरसः प्रभुः आययौ स्वगृहं तूष्णीं विद्वान् श्रीमदविक्रियाम् तर्ह्येव प्रतिबुद्धेन्द्रो गुरुहेलनमात्मनः गर्हयामास सदसि स्वयमात्मानमात्मना अहो बत मया साधु कृतं वैदभ्रबुद्धिना यन्मयैश्वर्यमत्तेन गुरुः सदसि कात्कृतः को गृह्येत् पण्डितो लक्ष्मीं त्रिविष्टपपतेरपि ययाहमासुरं भावन्नीतोऽद्य विबुधेश्वरः ये पारमेष्ठ्यधिषणमधितिष्ठन्न कञ्चन प्रत्युत्तिष्ठेदिति ब्रूयुर्धर्मन्ते न परं विदुः तेषां कुपथद्रष्टॄणां पततां तमसि ह्यधः ये श्रद्धधुर्वचस्ते वै मज्जन्त्यश्मप्लवा इव थाहममराचार्यमगाधधिषणं द्विजम् प्रसादयिष्येति शठः शीर्ष्णा तच्चरणं स्पृशन् एवं चिन्तयतस्तस्य मघोनो भगवान् गृहात् बृहस्पतिर्गतो दृष्टां गतिमध्यात्ममायया गुरोर्नाधिगतः संज्ञां परीक्षन् भगवान् स्वराट् ध्यायन् धियासुरैर्युक्तः शर्मणा लभतात्मनः तच्छ्रुत्वैवासुराः सर्व आश्रित्यौशनसम्मतम् देवान् प्रत्युद्यमं चक्रुर्दुर्मदा आततायिनः तैर्विसृष्टेषु भिस्तीक्ष्णैर्निर्भिन्नाङ्गोरुबाहवः ब्रह्माणं शरणं जग्मुः सहेन्द्रानतकन्धराः तांस्तथाभ्यर्दितान् वीक्ष्य भगवानात्मभूरजः कृपया परया देव उवाच परिसान्त्वयन् ब्रह्मोवाच अहो बत सुरश्रेष्ठा ह्यभद्रं वः कृतं महत् ब्रह्मिष्ठं ब्राह्मणं दान्तमैश्वर्यान्नाभ्यनन्दत तस्यायमनयस्यासीत् परेभ्यो वः पराभवः प्रक्षीणेभ्यः स्ववैरिभ्यः समृद्धानां च यत्सुराः मघवन् द्विषतः पश्य प्रक्षीणान् गुरुवतिक्रमात्
सम्प्रत्युपचितान् भूयः काव्यमाराध्य भक्तितः आददीरन्निलयनं ममापि भृगुदेवताः त्रिविष्टपङ्क्तिं गणयन्त्यभेद्यं मन्त्रा भृगूणामनुशिक्षितार्थाः न विप्रगोविन्दगवीश्वराणां भवन्त्यभद्राणि नरेश्वराणाम् तद्विश्वरूपं भजताशु विप्रं तपस्विनं त्वाष्ट्रमथात्मवन्तम् सभाजितोऽर्थान् सविधास्यते वो यदि क्षमिष्यध्वमुतास्य कर्म। श्रीशुक उवाच त एव मुदिता राजन् ब्रह्मणा विगतज्वराः ऋषिन् त्वाष्ट्रमुपव्रज्य परिष्वज्येदमब्रुवन्। देवाऊचुः वयं ते तिथयः प्राप्ता आश्रमं भद्रमस्तु ते कामः सम्पाद्यतां तातपितॄणां समयोचितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सताम् अपि पुत्रवतां ब्रह्मन् किमुत ब्रह्मचारिणाम् आचार्यो ब्रह्मणो मूर्तिः पिता मूर्तिः प्रजापतेः भ्राता मरुत्पतेर्मूर्तिर्माता साक्षात्क्षितेस्तनुः दयाया भगिनी मूर्तिर्धर्मस्यात्मा तिथिः स्वयम् अग्नेरभ्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणामार्तानाम् आर्तिं परपरा भवाम् तपसापनयन्तात सन्देशं कर्तुमर्हसि वृणीमहे त्वोपाध्यायं ब्रह्मिष्ठं ब्राह्मणं गुरुम् यथाञ्जसा विजेष्यामः सपत्नांस्तव तेजसा नो गर्हयन्ति ह्यर्थेषु यविष्ठाङ्घ्रभिवादनम् छन्दोभ्योऽन्यत्र न ब्रह्मन्वयो ज्यैष्ठ्यस्य कारणम्। ऋषिरुवाच अभ्यर्थितः सुरगणैः पौरोहित्ये महातपाः स विश्वरूपस्तानाः प्रसन्नः श्लक्ष्णया गिरा। विश्वरूप उवाच विगर्हितं धर्मशीलैर्ब्रह्मवर्चोपव्ययम् कथं नु मद्विधो नाथा लोकेशैरभियाचितः प्रत्याख्यास्यति तच्छिष्यः स एव स्वार्थ उच्यते अकिञ्चनानां हि धनं शिलोञ्छनं सतेन निर्वर्तितसाधुसत्क्रियः कथं विगर्ह्यन्तु करोम्यधीश्वराः पौरोधसंहृष्यति येन दुर्मतिः तथापि न प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणैरर्थैश्च साधये। श्रीशुक उवाच तेभ्य एवं प्रतिश्रुत्य विश्वरूपो महातपाः पौरोहित्यं ततश्चक्रे परमेण समाधिना सुरद्विषां श्रियं गुप्ताम् औशनस्यापि विद्यया आच्छिद्यादान्महेन्द्राय वैष्णव्या विद्यया विभुः यया गुप्तः सहस्राक्षो जिज्ञे सुरचमूर्विभुः तां प्राह स महेन्द्राय विश्वरूप उदारधीः यां प्रविश्यासुराञ्छश्वत्कक्ष्यान्नारायणात्मिकाम् अजैषीद्वृषभस्तात सिंहः क्षुद्रमृगानिव। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्यां बुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरूर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्
ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तु सर्वदिक्षु विनिर्दिशेत् विष्णवे नमः इत्यात्मानं परं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिरिमं मन्त्रमुदाहरेत् हरिर्विदध्यान् मम सर्वरक्षान्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थले च मायावटु वामनोऽव्यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पस्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजो मामुग्रधन्वा अखिलप्रमादान्नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद्धयशीर्षो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषान्तरार्चनात् कूर्मो हरिर्मान्निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद्द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादुत तत्कृतान्नो बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्कीकलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः माङ्केशवो गदया प्रातरव्याद् गोविन्द आसङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायन्त्रिधामावतु माधवो माम् दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सलक्ष्मा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विष्णुः श्रीमान् भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मने बिभ्रमत्समान्ताद्भगवत्प्रयुक्तम् दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमातृपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरीन् हृदयानि कम्पयन् त्वन्तिग्मधाराशिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंषि चर्मञ्छतचन्द्रच्छादयद्विषामघन्नो हरपापचक्षुषाम् यन्नो भयङ्ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो यन्ये श्रेयः प्रतीपकाः गरुडो भगवांस्तोत्रस्तोमच्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत्
सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावेन विकल्परहितः स्वयम् भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकम् विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यान् धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः साङ्गनोऽन्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थीन्यादाय विस्मितः प्राच्यप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तन्नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीशुक उवाच तस्यासन् विश्वरूपस्य शिरांसि त्रीणि भारत सोमपीठं सुरापीठमन्नादमिति शुश्रुम स वै बर्हिषि देवेभ्यो भागं प्रत्यक्षमुच्चकैः अददाद्यस्य पितरो देवास्तं प्रश्नयन् नृप स एव हि ददौ भागं परोक्षमसुरान् प्रति यजमानो वहद्भागं मातृस्नेहवशानुगः तद्देवहेलनं तस्य धर्मालीकं सुरेश्वरः आलक्ष्य तरसा भीतस्तच्छीर्षाण्यच्छिनदृशा सोमपीठं तु यत्तस्य शिर आसीत् कपिञ्जलः कलविङ्कः सुरापीठमन्नादं यत्सतित्तिरिः ब्रह्महत्यामञ्जलिना जग्राह यदपीश्वरः संवत्सरान्ते तदघं भूताशंसा विशुद्धये भूम्यं बुद्रुमयोषिद्भ्यश्चतुर्धा व्यभजद्धरिः भूमिस्तुरीयं जग्राह खातपूरवरेण वै ईरणं ब्रह्महत्याया रूपं भूमौ प्रदृश्यते तुरीयं छेदरोहेण वरेण जगृहुर्द्रुमाः तेषां निर्यासरूपेण ब्रह्महत्या प्रदृश्यते शश्वत्कामवरेणां हस्तुरीयं जगृहुस्त्रियः रजोरूपेण तास्वं होमासि मासि प्रदृश्यते द्रव्यभूयो वरेणापस्तुरीयं जगृहुर्मलम् तासु बुद्बुदफेनाभ्यां दृष्टं तद्धरि किल्बिषम् हतपुत्रस्ततस्त्वष्टा जुहावेन्द्राय शत्रवे इन्द्रशत्रो विवर्धस्वमाचिरञ्जहि विद्विषम् अथान्वाहार्यपचनादुत्थितो घोरदर्शनः कृतान्त इव लोकानां युगान्तसमये यथा विश्वग्विवर्धमानन्तमिषुमात्रं दिने दिने दग्धशैलप्रतीकाशं सन्ध्याभ्रानीकवाससम् तप्तताम्रशिखाश्मश्रुं मध्याह्नार्कोग्रलोचनम् देदीप्यमानत्रिशिखे शूल आरोप्य रोदसी नृत्यन्तमुन्नदन्तं च चालयन्तं पदामहीम् दरीगम्भीरवक्त्रेण पिबन्तं च नभस्तलम् लिहन्तं जिह्वयर्क्षाणि ग्रसन्तं भुवनत्रयम्
महता रौद्रदंष्ट्रेण जृम्भयन्तं मुहुर्मुहुः वित्रस्ता दुद्रुवुर्लोका वीक्ष्य सर्वे दिशो दश येनावृता इमे लोकास्तमसा त्वाष्ट्रमूर्तिना स वै वृत्र इति प्रोक्तः पापः परमदारुणः तन्निजघ्नुरभिद्रुत्य सगणा विबुधर्षभाः स्वैः स्वैर्दिव्यास्त्रशस्त्रौघैः सोऽग्रसत्तानि कृत्स्नशः ततस्ते विस्मिताः सर्वे विषण्णाग्रस्ततेजसः प्रत्यञ्चमादिपुरुषमुपतस्थुः समाहिताः देवाऊचुः वायुवम्बराज्ञप्क्षितयस्त्रिलोका ब्रह्मादयो ये वयमुद्विजन्तः हराम यस्मै बलिमन्तकोऽसौ बिभेति यस्मादरणं ततो नः अविस्मितं परिपूर्णकामं स्वेनैव लाभेन समं प्रशान्तम् विनोपसर्पत्यपरं हि बालिशश्वलाङ्गुलेनातितितर्ति सिन्धुम् यस्योरुषरुङ्गे जगतीं स्वनावं मनुर्यथा बध्यततारदुर्गम् स एव नस्त्वाष्ट्रभयाद्दुरन्तात्राताश्रितान् वारिचरोऽपि नूनम् पुरा स्वयं भूरपि संयमां भस्युदीर्णवातोर्मिरवैः कराले एको रविन्दात्पतितस्ततार तस्माद्भयाद्येन स नोऽस्तु पारः य एक ईशो निजमायया नः ससर्जयेनानुसृजाम विश्वम् वयं च यस्यापि पुरः समेताः पश्यामलिङ्गं पृथगीशमानिनः यो नः सपत्नैर्भृशमर्द्यमानान् देवर्षितिर्यङ्घृषु नित्य एव कृतावतारस्तनुभिः स्वमायया कृत्वात्मसात् पाति युगे युगे च तमेव देवा वयमात्मदैवतं परं प्रधानं पुरुषं विश्वमाद्यम् व्रजाम सर्वे शरणं शरण्यं स्वानां स नो धास्यति शं महात्मा श्रीशुक उवाच इति तेषां महाराजसुराणामुपतिष्ठताम् प्रतीच्यान्दिश्य भूदाविशङ्खचक्रगदाधरः आत्मतुल्यैः षोडशभिर्विना श्रीवत्सकौस्तुभौ पर्युपासितमुन्निद्रशरदम्बुरुहे दृष्ट्वा तममराः सर्वे ईक्षणाह्लादविक्लवाः दण्डवत्पतिता भूमौ शनैरुत्थाय तुष्टुवुः देवाऊचुः नमस्ते यज्ञवीर्याय वयसे उत ते नमः नमस्ते अस्तु चक्राय नमोऽस्तु पुरुहूतये यत्ते गतीनां तिसृणामीशितुः परमं पदम् नार्वाचीनो विसर्गस्य धातुर्वेदितुमर्हति ॐ नमस्ते भगवन्नारायण वासुदेवादिपुरुष महापुरुष महानुभाव परममङ्गल परमकल्याण परमकारुणिक परमहंस परिव्राजकैः परमेणात्मयोगसमाधिना परिभावितपरिस्फुटितपारमहंस्य धर्मेणोद्घाटितमः कपाटद्वारेणापावृते आत्मलोके स्वयमुपलब्धो निजसुखानुभवो भवान् दुरवबोध इव तव विहारयोगो यदशरणो शरीर इदमनपेक्षितास्मत्समवायः सात्मनैवाविक्रियमाणेन सगुणमगुणसृजसि पासि हंसि अथ तत्र भगवान् किं देवदत्तवदिह गुणविसर्गापतितः पारतन्त्र्येण स्वकृतकुशलाकुशलफलमुपाददाति आहोस्विदात्मा राम उपशमशीलः समञ्जसदर्शन उदास्त इति हवावनविदामः न हि विरोध उभयम् भगवत्यपरिगणितगुणगण ईश्वर अनवगाह्यमाहात्म्ये अर्वाचीनविकल्पवितर्कविचारप्रमाणाभासकुतर्कशास्त्रकलिलान्तःकरणदुरवग्रहवादिनां च विवादानवसरे उपरतसमस्तमायामये केवलस्वात्ममायामन्तर्धायको नु दुर्घट इव भवति स्वरूपद्वयाभावात् समविषममतीनां मतमनुसरसि यथा रज्जुखण्डः सर्पादिधियाम् स एव नः सर्ववस्तुषु वस्तुस्वरूपः सर्वेश्वरः
सकलजगत्कारणकारणभूतः सर्वप्रत्यगात्मत्वात् सर्वगुणाभासोपलक्षित एक एव पर्यवशेषितः। अथ हवाव तव महिमा महामृतरससमुद्रविप्लुषा सकृल्लीढया स्वमनसि निष्यन्दमाना नवरतसुखेन विस्मारितदृष्टश्रुतविषयसुखलेशाभासाः परमभागवता एकान्तिनो भगवति सर्वभूतप्रियसुहृदी सर्वात्मनि निरन्तरनिर्वृतमनसः कथमुह वा एते मधुमथन पुनः स्वार्थकुशला ह्यात्मप्रियसुहृदः साधवस्त्वच्चरणाम्बुजानुसेवां विसृजन्ति न यत्र पुनरयं संसारपरिवर्तः त्रिभुवनात्मभवनत्रिविक्रमत्रिनयना त्रिलोकमनोहरानुभाव तवैव विभूतयो भूवन् दितिजतनुजादयश्चापि तेषामनुपक्रमसमयोऽयमिति स्वात्ममायया सुरनरमृगमिश्रितजलचराकृतिभिः यथापराधं दण्डं दधर्थावतीर्य एवमेनमपि भगवन् जहित्वाष्ट्रं वृत्रासुरं यदि मन्यसे माकन्तावकानान्तव चरणनलिनयुगलध्यानानुबद्धहृदयनिगडानां त्वलिङ्गविधारणेनात्मसात्कृतानाम् अनुकम्पानुरञ्जितविशदरुचिरशिशिरस्मितावलोकनेन विगलितमधुरमुखरितवचसामृतकलया चान्तस्तापमनघार्हसि शमयितुम् अथ भगवंस्तवास्माभिरखिलजगदुत्पत्तिस्थितिलयनिमित्तायमानदिव्यमाया विनोदस्य सकलजीवनिकायानामन्तरहृदयेषु बहिरपि च ब्रह्मप्रत्यगात्मस्वरूपेण प्रधानरूपेण यथा देशकालदेहावस्थानविशेषं तदुपादानोपलम्भकतयानुभवतः सर्वप्रत्ययसाक्षिणः आकाशशरीरस्य साक्षात् परब्रह्मणः परमात्मनः कियानिह वा अर्थविशेषो विज्ञापनीयः स्याद्विस्फुलिङ्गादिभिरिव हिरण्यरेतसः अत एव स्वयं तदुपकल्पयास्माकं भगवतः परमगुरोस्तव चरणशतपलाशच्छायाम् विविधवृजिनसंसारपरिश्रमोपशमनीमुपसन्नानाम् यत्कामेनोपसादिताः अथो ईशजहित्वाष्ट्रं ग्रसन्तं भुवनत्रयम् ग्रस्तानि येन नः कृष्णतेजांस्यस्त्रायुधानि च हंसाय दभ्रनिलयाय निरीक्षकाय कृष्णाय मृष्टयशसे निरुपक्रमाय सत्सङ्ग्रहाय भवपान्थनिजाश्रयाय शश्वद्वरिष्ठगतये हरये नमस्ते। श्रीशुक उवाच अथैव मीडितो राजन् सादरं त्रिदशैर्हरिः स्वमुपस्थानमाकर्ण्य प्राहतानभिनन्दितः। श्रीभगवानुवाच प्रीतोऽहं वस्सुरश्रेष्ठा मदुपस्थानविद्यया आत्मैश्वर्यस्मृतिः पुंसां भक्तिश्चैव यया मयि किन्दुरापं मयि प्राप्ते तथापि विबुधर्षभाः मय्येकान्तमतिर्नान्यन्मत्तो वाञ्छति तत्त्ववित् न वेदकृपणः श्रेय आत्मनो गुणवस्तुदृक् तस्य तानिच्छतो यच्छे यदि सोऽपि तथाविधः स्वयं निःश्रेयसं विद्वान्न वक्त्यज्ञाय कर्मभिः नरातिरोगिणोपथ्यं वाञ्छतोऽपि भिषक्तमः मघवन्यात भद्रं वो दध्यं च मृषिसत्तमम् विद्याव्रततपःसारङ्गात्रं याचतमाचिरम् स वै ह्यधिगतो दध्यं अश्विभ्यां ब्रह्मनिष्कृतं तद्वा अश्वशिरन्नामतयोरमरतां व्यधात् कृत्स्नं चाथर्वणं त्वाष्ट्रं वर्मा भेद्यं मदात्मकम् विश्वरूपाय यत्प्रादात् त्वाष्ट्राय त्वमधास्ततः युष्मभ्यं याचितो दध्यं धर्मज्ञोऽङ्गानि दास्यति ततस्तैरायुधश्रेष्ठो विश्वकर्मविनिर्मितः येन वृत्रशिरो हर्ता मत्तेजोपबृंहितः
तस्मिन् विनिहते यूयन्ते जोस्त्रायुधसम्पदः भूयः प्राप्स्यथ भद्रं वो न हिंसन्ति च मत्परान्।